గోవింద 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 గోవింద. एनं मिमीते मिमीते तस्मात् नानावीर्याः नानावीर्या अङ्गुलयः नानावीर्या इति नानावीर्याः अङ्गुलयः सर्वासु सर्वास्वङ्गुष्ठम् निगृह्णाति गृह्णाति तस्मात् समावद्वीर्यः समावद्वीर्योऽन्याभिः समावद्वीर्य इति समावत् वीर्यः अन्याभिरङ्गुलिभिः अङ्गुलिभिस्तस्मात् अङ्गुलिभिरित्यङ्गुलिभिः तस्मात् सर्वाः सञ्चरति चरति यत् सः सर्वाभिः सर्वाभिर्मिमीत मिमीत सर्गश्लिष्टा अङ्गुलयः सर्गश्लिष्टा इति संश्लिष्टाः अङ्गुलयो जायेरन्नेकयैकया एकयैकयोत्सर्गम् एकयैकयेत्येकया एकया उत्सर्गम् मिमीते उत्सर्गमित्युत्सर्गम् मिमीते तस्मात् विभक्ता जायन्ते विभक्ता इति विभक्ताः जायन्ते पञ्चकृत्वः कृत्वो यजुषा मिमीते पञ्चाक्षरा पङ्क्तिः पञ्चाक्षरेति पञ्च अक्षरा पङ्क्तिः पाङ्क्तः पान्तो यज्ञः यज्ञो यज्ञम् यज्ञमेव अपरुन्धे रुन्धे पञ्चकृत्वः कृत्वस्तूष्णीम् दशसम्पद्यन्ते पद्यन्ते दशाक्षरा विराट् दशाक्षरेति दश अक्षरा विराडन्नम् विराडिति विराट् अन्नम् विराट् विराजा विराडिति विराट् विराजैव विराजेति विराजा एवान्नाद्यम् अन्नाद्यमित्यन्नाद्यम् अवरुन्धे रुन्धे यद्यजुषा मिमीते भूतमेव अवरुन्धे रुन्धे यत्तूष्णीम् भविष्यद्यत् यद्वै तावानेव सोमः स्याद्यावन्तम् मिमीते यजमानस्य
यजमानस्यैव एव स्यात् स्यान्न नापि अपि सदस्यानां प्रजाभ्यः प्रजाभ्यस्त्वा प्रजाभ्य इति प्रजाभ्यः त्वेति समूहति ऊहति सदस्यानेव एवान्वा भजति वाससा अन्वा भजतीत्यनु आभजति वाससोप उपनह्यति नह्यति सर्वदेवत्यम् वै सर्वदेवत्यमिति सर्वदेवत्यम् वै वासः सर्वाभिरेव एनम् देवताभिः समर्थयति अर्थयति पशवो वै सोमः प्राणायत्वा प्राणायेति प्राणाय त्वेति उपनह्यति प्राणमेव प्राणमिति प्राणम् एव पशुषु दधाति व्याणायत्वा व्याणायेति अनाय त्वेति अनुशृण्ठति व्यानमेव व्यानमिति अनम् एव पशुषु दधाति तस्मात् स्वपन्तम् प्राणानिति प्राणाः न जहतीति यत् कलयाते ते शफेन ते क्रीणानीति इति पणेतागो अर्घगुं सोमम् अगो अर्घमित्यगो अर्घम् सोमम् कुर्यादगो अर्घम् अगो अर्घम् यजमानम् अगो अर्घमित्यगो अर्घम् यजमानमगो अर्घम् अगो अर्घमध्वर्युम् अगो अर्घमित्यगो अर्घम् अध्वर्युम् गोस्तु महिमानन्न नाव अवतिरेद्गवाते ते क्रीणानीति इत्येव ब्रूयाद् गो अर्घमेव गो अर्घमिति गो अर्घम् एव सोमम् करोति गो अर्घम् यजमानम् गो अर्घमिति गो अर्घम् यजमानम् गो अर्घमध्वर्युम् गो अर्घमिति गो अर्घम् अध्वर्युर्न गोर्महिमानम् अवतिरति अजया क्रीणाति सतपसमेव सतपसमिति सतपसम् एनम् क्रीणाति हिरण्येन क्रीणाति सशुक्रमेव सशुक्रमिति सशुक्रम् एनम् क्रीणाति धेन्वा क्रीणाति साशिरमेव साशिरमिति साशिरम् एनम् क्रीणाति ऋषभेण क्रीणाति सेन्द्रमेव सेन्द्रमिति स इन्द्रम्
एनं क्रीणाति क्रीणात्यनडुहा अनडुहा क्रीणाति क्रीणाति वह्निः वह्निर्वै वा अनड्वान् अनड्वान् वह्निना वह्निनैव एव वह्नि वह्नियज्ञस्य यज्ञस्य क्रीणाति क्रीणाति मिथुनाभ्याम् मिथुनाभ्याम् क्रीणाति क्रीणाति मिथुनस्य मिथुनस्यावरुद्ध्यै अवरुद्ध्यै वाससा अवरुद्ध्या इत्यवरुद्ध्यै वाससा क्रीणाति क्रीणाति सर्वदेवत्यम् सर्वदेवत्यम् वै सर्वदेवत्यमिति सर्वदेवत्यम् वै वासः वासः सर्वाभ्यः सर्वाभ्य एवैनम् एनम् देवताभ्यः देवताभ्यः क्रीणाति क्रीणाति दश सम्पद्यन्ते पद्यन्ते दशाक्षरा दशाक्षरा विराट् दशाक्षरेति दश अक्षरा विराडन्नम् विराडिति विराट् अन्नम् विराट् विराट् विराजा विराडिति विराट् विराजैव विराजेति विराजा एवान्नाद्यम् अन्नाद्यमव अन्नाद्यमित्यन्न अद्यम् अवरुन्धे रुन्धे तपसः तपसस्तनूः तनूरसि असि प्रजापतेः प्रजापतेर्वर्णः प्रजापतेरिति प्रजापतेः वर्ण इति इत्याह आह पशुभ्यः पशुभ्य एव पशुभ्य इति पशुभ्यः एव तत् तदध्वर्युः अध्वर्युर्नि निह्नुते निह्नुत आत्मनः आत्मनो नाव्रस्काय अनाव्रस्काय गच्छति अनाव्रस्कायेत्यनाव्रस्काय गच्छति श्रियम् श्रियम् प्रपशून् पशूनाप्नोति आप्नोति यः य एवम् वेद वेद शुक्रम् शुक्रम् ते शुक्रेण शुक्रेण क्रीणामि क्रीणामीति इत्याह आह यथा यजुः यथा यजुरेव यथा यजुरिति यथा यजुः एवैतत् एतद्देवाः देवा वै येन हिरण्येन हिरण्येन सोममक्रीणन् अक्रीणन् तदभीषः अभीषः पुनः अभीषहेत्यभीषः पुनरा आददत अददतनः को हि तेजसा तेजसा विक्रेष्यते विक्रेष्यत इति विक्रेष्यते इति येन हिरण्येन सोमम् क्रीणीयात् तदभीषः अभीषः पुनः अभीषहेत्यभीषः पुनरा आददीत ददीत तेजः तेज एवात्मन् आत्मन् धत्तेऽस्मे अस्मे ज्योतिः अस्मे इत्यस्मे ज्योतिः सोमविक्रयिणी तमः सोमविक्रयिणीति सोमविक्रयिणी तम इति इत्याह आह ज्योतिः ज्योतिरेव यजमाने दधाति तमसा सोमविक्रयिणम्
सोमविक्रयिणमर्पयति सोमविक्रयिणमिति सोमविक्रयिणम् अर्पयति यद् यदनुपग्रथ्य अनुपग्रथ्य हन्यात् अनुपग्रथ्येत्यनुपग्रथ्य हन्यात् दन्तशूकाः दन्तशूकास्ताम् तागुं समागुं सर्पाः सर्पाः स्युः स्युरिदम् इदमहम् अहगुं सर्पाणाम् दन्तशूकानाम् ग्रीवाः ग्रीवा उपग्रथ्नामि ग्रथ्नामीति इत्याह आह दन्तशूकाः अदन्तशूकास्ताम् तागुं समागुं सर्पाः सर्पा भवन्ति तमसा सोमविक्रयिणम् विद्यति सोमविक्रयिणमिति सोमविक्रयिणम् विद्यति भ्राजेति इत्याह आहैते एते वै वा अमुष्मिल्लोके सोममरक्षन्तेभ्यः तेभ्योऽधि सोममा आहरन् यदेतेभ्यः सोमक्रयणानिति सोमक्रयणान् अनुदिशेदक्रीतः अनुदिशेदित्यनुदिशेत् अक्रीतोऽस्य अस्य सोमस्यात् स्यान्न नास्य अस्यैते एते अमुष्मिल्लोके सोमगुं रक्षेयुर्यदेतेभ्यः सोमक्रयणाननुदिशति सोमक्रयणानिति सोमक्रयणान् अनुदिशति क्रीतः अनुदिशतीत्यनुदिशति क्रीतोऽस्य अस्य सोमो भवत्येतेस्य अस्यामुष्मिल्लोके सोमगुं रक्षन्तीति रक्षन्ति वारुणो वै क्रीतः सोम उपनद्धो मित्रः उपनद्ध इत्युपनद्धः मित्रो नः येहि सुमित्रधाः सुमित्रधा इति सुमित्रधाः इत्याह आह शान्त्या इन्द्रस्योरुमा आविश दक्षिणमिति इत्याह आह देवा वै यगुं सोममक्रीणन्तम् तमिन्द्रस्योरौ दक्षिण आसादयन्नेषः एष खलु वै वा एतरिहीन्द्रः इन्द्रो यो यजते तस्मादेवमाह आहूत् उदायुषा आयुषा स्वायुषेति आयुषा इत्याह आह देवता अन्वारभ्येत्यनु आरभ्य तिष्ठत्युरु अन्तरिक्षमनु अन्विः इहीति इत्याह
अन्तरिक्षदेवत्यः अन्तरिक्षदेवत्योः अन्तरिक्षदेवत्य इत्यन्तरिक्षदेवत्यः एतरिहि सोमः सोमोदित्याः अदित्याः सदः सदोऽसि अस्यदित्याः अदित्याः सदः सदा आसीद सीदेति इत्याह आह यथा यजुः यथा यजुरेव यथा यजुरिति यथा यजुः एवैतत् एतद्वि वै वा एनमेतत् एतदर्थयति अर्थयति यत् यद्वारुणम् वारुणगुं सन्तम् मैत्रम् करोति वारुण्यर्चा ऋचा साधयति स्वयैव एनम् देवतया समर्थयति अर्थयति वाससा पर्यानह्यति सर्वदेवत्यम् पर्यानह्यतीति आनह्यति सर्वदेवत्यम् वै सर्वदेवत्यमिति सर्वदेवत्यम् वै वासः सर्वाभिरेव एनम् देवताभिः समर्थयति अर्थयत्यथो रक्षसाम् अथो इत्यथो रक्षसामपहत्यै वनेषु अपहत्या इत्यपहत्यै वनेषु अन्तरिक्षम् ततानेति इत्याह आह वनेषु हि अन्तरिक्षम् ततान वाजमर्वत्सु अर्वत्स्वित्यर्वत्सु इत्याह आह वाजगुं ह्यर्वत्सु अर्वत्सु पयः अर्वत्स्वित्यर्वत्सु पयो अघ्नियास्विति इत्याह आह पयः पयो हि ह्यघ्नियासु अघ्नियासु हृत्सु क्रतुम् हृत्स्विति हृत्सु क्रतुमिति इत्याह आह हृत्सु हि हृत्स्विति हृत्सु हि क्रतुम् वरुणो विक्ष्वग्निम् अग्निमिति इत्याह आह वरुणो हि विक्ष्वग्निम् अग्निम् दिवि सूर्यमिति इत्याह आह दिवि हि सूर्यगुं सोममद्रौ अद्राविति इत्याह आह ग्रावाणो वै वा अद्रयस्तेषु वै वा एष सोमम् दधाति यः यो यजते तस्मादेवमाह आहूत् उद्यम् त्यञ्जातवेदसम् जातवेदसमिति जातवेदसम् इति सौर्यर्चा ऋचा कृष्णाजिनम् प्रत्यानह्यति कृष्णाजिनमिति कृष्ण अजिनम् प्रत्यानह्यति रक्षसा प्रत्यानह्यतीति प्रति आनह्यति रक्षसामपहत्यै अपहत्या उस्रौ अपहत्या इत्यपहत्यै उस्रावा इतम् धूरुषाहाविति धूः स
साहौ इत्याह आह यथा यजुः यथा यजुरेव यथा यजुरिति यथा यजुः एवैतत् एतत् प्रच्यवस्व च्यवस्व भुवः भुवस्पते पत इति इत्याह आह भूतानाम् भूतानामुहि शेषः एषपतिः पतिर्विश्वानि विश्वान्यभि अभिधामानि धामानीति इत्याह आह विश्वानि विश्वानि शेषः एषोभि अभिधामानि धामानि प्रच्यवते प्रच्यवते मा प्रच्यवत इति प्रच्यवते मा त्वा परिपरि परिपरि विदत् परिपरीति परिपरि विददिति इत्याह आहयत् यदेव एवादः अदः सोमम् सोममाह्रियमाणम् आह्रियमाणम् गन्धर्वः आह्रियमाणमित्याह्रियमाणम् गन्धर्वो विश्वावसुः विश्वावसुः पर्यमुष्णात् विश्वावसुरिति विश्ववसुः पर्यमुष्णात् तस्मात् पर्यमुष्णादिति परि अमुष्णात् तस्मादेवम् एवमाह आहापरिमोषाय अपरिमोषाय यजमानस्य अपरिमोषायेत्यपरिमोषाय यजमानस्य स्वस्त्ययनी स्वस्त्ययन्यसि स्वस्त्ययनीति स्वस्ति अयनी असीति इत्याह आह यजमानस्य यजमानस्यैव एवैषः एष यज्ञस्य यज्ञस्यान्वारम्भः अन्वारम्भो नवच्छित्यै अन्वारम्भ इत्यनु आरम्भः अनवच्छित्यै वरुणः अनवच्छित्या इत्यनवच्छित्यै वरुणो वै वा एषः एष यजमानम् यजमानमभि अभ्या ऐति एति यत् यत्क्रीतः क्रीतः सोमः सोम उपनद्धः उपनद्धो नमः उपनद्ध इत्युपनद्धः नमो मित्रस्य मित्रस्य वरुणस्य वरुणस्य चक्षसे चक्षस इति इत्याह आह शान्त्यै शान्त्या सोमम् सोमम् वहन्ति वहन्त्यग्निना अग्निना प्रतिष्ठते तिष्ठते तौ तौ सम्भवन्तौ सम्भवन्तौ यजमानम् सम्भवन्ताविति सम्भवन्तौ यजमानमभि सम्भवतः भवतः पुरा पुरा खलु खलु वावैषः एष मेधाय मेधायात्मानम् आत्मानमारभ्य आरभ्य चरति आरभ्येत्यारभ्य चरति यः यो दीक्षितः दीक्षितो यत् यदग्निशोमीयम् अग्निशोमीयम् पशुम् अग्निशोमीयमित्यग्निशोमीयम् पशुमालभते आलभत आत्मनिष्क्रयणः आलभत इत्यालभते आत्मनिष्क्रयण एव आत्मनिष्क्रयण इत्यात्मनिष्क्रयणः एवास्य अस्य सः स तस्मात् तस्मात् तस्य नाश्यम् आश्यम् पुरुषनिष्क्रयणः पुरुषनिष्क्रयण इव पुरुषनिष्क्रयण इति पुरुषनिष्क्रयणः इव हि यथो अथो खलु अथो इत्यथो खल्वाहुः आहुरग्निशोमाभ्याम्
अग्निशोमाभ्याम् वै अग्निशोमाभ्यामित्यग्नि सोमाभ्याम् वा इन्द्रः इन्द्रो वृत्रम् वृत्रमहन् अहन्निति इति यत् यदग्निशोमीयम् अग्निशोमीयम् पशुम् अग्निशोमीयमित्यग्नि सोमीयम् पशुमालभते आलभते वार्प्रघ्नः आलभत इत्यालभते वार्त्रघ्न एव वार्त्रघ्न इति वार्त्रघ्नः देवास्य अस्य सः तस्मादु उवास्यम् आस्यम् वारुण्यर्च ऋचा परिचरति चरति स्वयैव एवैनम् एनम् देवतया परिचरति चरतीति चरति उभौ विमुच्यातिथ्यम् विमुच्येति विमुच्य आतिथ्यम् गृह्णीयाद्यज्ञम् छिन्द्याद्यत् यदुभौ अविमुच्य यथा अविमुच्येत्यविमुच्य यथा अनागतायातिथ्यम् अनागतायेत्यनागताय आतिथ्यम् क्रियते तादृगेव एव तद्विमुक्तः विमुक्तोऽन्यः विमुक्त इति विमुक्तः अन्यो अनड्वान् भवत्यविमुक्तः अविमुक्तोऽन्यः अविमुक्त इत्यविमुक्तः अन्योऽथ आदिथ्यम् गृह्णाति यज्ञस्य सन्तत्यै पत्नी सन्तत्या इति सन्तत्यै पत्न्यन्वारभते पत्नी अन्वारभत इत्यनु आरभते पत्नीः हि पारिणह्यस्येति पारिणह्यस्य ईशे पत्न्यैव अनुमतन्निः अनुमतमित्यनुमतम् निर्वपति यद्वै पत्नी यज्ञस्य करोति मिथुनम् तदथो पत्न्याः अथो इत्यथो पत्न्या एवैषः एष यज्ञस्यान्वारम्भः अन्वारम्भो नवच्छित्यै अन्वारम्भ इत्यनो आरम्भः अनवच्छित्यै यावद्भिः अनवच्छित्या इत्यनवच्छित्यै यावद्भिरिति यावद्भिः वै राजानुचरैः अनुचरैरागच्छति अनुचरैरित्यनुचरैः आगच्छति सर्वेभ्यः आगच्छतीत्यागच्छति सर्वेभ्यो वै तेभ्यः आतिथ्यम् क्रियते छन्दागुंसि खलु वै सोमस्य राज्ञः अनुचराण्यग्नेः अनुचराणीत्यनुचराणि आतिथ्यमसि असि विष्णवे त्वेति इत्याह गायत्र्या एवैतेन करोति
करोति सोमस्य सोमस्यातिथ्यम् आदिथ्यमसि असि विष्णवे विष्णवे त्वा त्वेति इत्याह आह त्रिष्टुभे त्रिष्टुभ एवैतेन एतेन करोति करोत्यतिथेः अतिथेरातिथ्यम् आतिथ्यमसि असि विष्णवे विष्णवे त्वा त्वेति इत्याह आह जगत्यै जगत्या एवैतेन एतेन करोति करोत्यग्नये अग्नये त्वा रायस्पोषदावुन्ने रायस्पोषदावुन्ने विष्णवे रायस्पोषदावुन्न इति रायस्पोषदावुन्ने विष्णवे त्वा त्वेति इत्याह आहानुष्टुभे अनुष्टुभ अनुष्टुभ इत्यनुस्तुभे एवैतेन एतेन करोति करोति श्येनाय श्येनाय त्वा सोमभृते सोमभृते विष्णवे सोमभृत इति सोमभृते विष्णवे त्वा त्वेति इत्याह आह गायत्र्यै गायत्र्या एवैतेन एतेन करोति करोति पञ्च पञ्च कृत्वो गृह्णाति गृह्णाति पञ्चाक्षरा पङ्क्तिः पञ्चाक्षरेति पञ्च अक्षरा पङ्क्तिः पाङ्क्तः पाङ्क्तो यज्ञः यज्ञो यज्ञम् यज्ञमेव एवाप अवरुन्धे रुन्धे ब्रह्मवादिनः ब्रह्मवादिनो वदन्ति ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति कस्मात् कस्मात् सत्यात् गायत्र्यै गायत्र्या उभयतः उभयत आतिथ्यस्य क्रियते क्रियत इति यत् यदेव एवादः अदः सोममा आहरत् तस्मात् गायत्र्यै गायत्र्या उभयतः आतिथ्यस्य क्रियते क्रियते पुरस्ताच्च चोपरिष्टात् उपरिष्टाच्च शिरः शिरो वै एतद्यज्ञस्य यदातिथ्यम् आतिथ्यन्नवकपालः नवकपालः पुरोडाशः नवकपाल इति नवकपालः पुरोडाशो भवति तस्मान्नवधा शिरः नवधेति नवधा शिरो विश्यूतम् नवकपालः विश्यूतमिति विस्यूतम् नवकपालः पुरोडाशः नवकपाल इति नवकपालः पुरोडाशो भवति ते त्रयस्त्रिकपालाः त्रिकपाला इति त्रिकपालाः त्रिवृता स्तोमेन त्रिवृतेति त्रिवृताः स्तोमेन संविताः संवितास्तेजः संविता इति संविताः त्रिवृत्तेजः त्रिवृदिति त्रिवृत् तेज एव यज्ञस्य शीर्षम् दधाति नवकपालः पुरोडाशः नवकपाल इति नवकपालः
पुरोडाशो भवति भवति ते त्रयः त्रयस्त्रिकपालाः त्रिकपालास्त्रिवृता त्रिकपाला इति त्रिकपालाः त्रिवृता प्राणेन त्रिवृतेति त्रिवृता प्राणेन संविताः प्राणेनेति अनेन संवितास्त्रिवृत् संविता इति संविताः त्रिवृद्वै त्रिवृदिति त्रिवृत् वै प्राणः प्राणस्त्रिवृतम् प्राण इति प्राणः त्रिवृतमेव त्रिवृतमिति त्रिवृतम् एव प्राणम् प्राणमभिपूर्वम् प्राणमिति प्राणम् अभिपूर्वं यज्ञस्य अभिपूर्वमित्यभिपूर्वम् यज्ञस्य शीर्षन् दधाति दधाति प्रजापतेः प्रजापतेर्वै प्रजापतेरिति प्रजापतेः वा एतानि पक्ष्माणि यदश्वबालाः अश्वबाला ऐक्षवी अश्वबाला इत्यश्वबालाः ऐक्षवी तिरश्ची ऐक्षवी इत्यैक्षवी तिरश्चीयत् तिरश्ची इति तिरश्ची यदाश्वबालः आश्वबालः प्रस्तरः आश्वबाल इत्याश्वबालः प्रस्तरो भवति प्रस्तर इति प्रस्तरः भवत्यैक्षवी ऐक्षवी तिरश्ची ऐक्षवी इत्यैक्षवी तिरश्ची प्रजापतेः तिरश्ची इति तिरश्ची प्रजापतेरेव प्रजापतेरिति प्रजापतेः एव तच्चक्षुः चक्षुः संभरति भरति देवाः देवा वै या आहुतिरजुहवुः आहुतिरित्याहुतिः अजुहवुस्ताः ता असुरा निष्कावमादन् आदन्ते ते देवाः काश्मर्यमपश्यन् कर्मण्यो वै कर्मैनेन येनेन कुर्वीतेति इति ते काश्मर्यमयान् परिधीन् काश्मर्यमयानिति काश्मर्यमयान् परिधीन कुर्वत परिधीनिति परिधीन् अघाते विष्णो विदुषा चिदृभ्यः स्तोमो यज्ञस्य राज्यो हविष्मतः यः पूर्याय वेधसे न वीयसे सुमज्जानये विष्णवे ददाशति यो जातमस्य महतो महिभ्रवात् सेदुश्रवोभिर्युज्यञ्चिदभ्यसत् तमुस्तोदारः पूर्यै यथा विदहृतस्य गर्भगुं हविषा पिपर्तन आस्य जानन्तो नाम चिद्विवर्तन बृहत्ते विष्णो सुमतिं भजामहे हरिः ॐ श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कट
निवासाय श्री